व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयं नो मृत्युश्च तदामृतं च समभूत् नान्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यता किल परानन्दप्रकाशात्मना कालकर्मगुणाश्च जीवनिवहाः विश्वं च कार्यं विभो चिल्लीलारतिमेषु हि त्वयि तदा निर्लीनताम् आययुः तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपरार्धकालविगता वीक्षा सिसृक्षात्मिकां बिभ्राणे त्वयि सुक्षुभे त्रिभुवने भावाय माया स्वयं मायादः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदतुः तस्या सहायक्रियां माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधितात भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोध निष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमा त्रिविधता आसाद्य वैकारिको भूयस्तैजस तामसौ इति भवन् आद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृत दिशा वातार्कभाष्यस्विनो वन्नीन्द्राच्युत मित्रकान् विदुविधि श्रीरुद्रशारीरकान् भूमन् मानसबुद्ध्यहङ्कृतिमिलत् चित्ताख्यवृत्त्यन्विदं तच्छान्तःकरणं विभो तव बलात् सत्त्वांश एवासृज जातस्तैजसतो दशेन्द्रियगणः तत्तामसांशात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनि त्वद्बलात् शब्दात् व्योमः ततः ससर्जित विभो स्पर्शं ततो मारुतं तस्माद्रूपमतो महोत च रसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनात् आद्याद्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तदेन्द्रियगणाः देवाश्च जादा पृथक् नोषे भुवनाण्ड निर्मितिविधो देवैरमीभिस्तदा त्वं नानाविधशुक्तिभिर्नुतगुणः तत्त्वान्यमून्याविशन् चेष्टाशक्तिमुदीर्यतानि घटयन् हैरण्यमण्डं यदाह अण्डं तत्खलु पूर्वसृष्टसलिले अधिष्ठत्सहस्रं समाह निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपं विराडाह्वयं साहस्रैकरपादमूर्धनिवहैः
निःशेषजीवात्मको निर्भातोऽसि मरुत्पुराधिप समां त्रायस्व सर्वामयात्। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।